द्वादश स्कन्धः तत् त्रयोदशोऽध्यायः 13th chapter। सूत उवाच यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणाः देवाय तस्मै नमः। पृष्ठे भ्राम्यद मन्द मन्दरगिरिग्रावाग्रगण्डूयनान् निद्रालो कमटाकृतेर्भगवतः श्वासानिलापान्तु वः यत्संस्कारकलानुवर्तनवशात् वेलानिधेनाम्बसा यातायातमतन्द्रिकम् जलनिधेये न अद्यापि विश्राम्यते। पुराण संख्या संभूतिः अस्य वाच्यः प्रयोजने दानं दानस्य माहात्म्यं पाठादेश्च निबोधत। ब्राह्मं दशसहस्राणि पार्वं पञ्चोनषष्टि च श्री वैष्णवं त्रयोविंशत् चतुर्विंशतिशैवकं दशाष्टौ श्री भागवतं नारदं पञ्चविंशतिः मार्कण्डं नववाह्नं च दश पञ्चचतुष्शयं चतुःशतं चतुर्दश भविष्यं स्यात् तथा पञ्चशतानि च दशाष्टौ ब्रह्मवैवर्तं लिङ्गमेकादशैव तु चतुर्विंशतिवाराहम् एकाशीतिसहस्रकं स्कान्दं शतं तथा चैकं वामनं दश कीर्तितं कौर्वं सप्तदशाख्यातं मात्स्यं तत्तु चतुर्दश एकोनविंशत् सौपर्णं ब्रह्माण्डं द्वादशैव तु एवं पुराण संदोहः चतुर्लक्ष उदाहृतः तत्राष्टादशसहस्रं श्रीभागवतमिष्यते इदं भगवता पूर्वं ब्रह्मणे नाभिपङ्कजे स्थिता भवभीताय कारुण्यार्थं प्रकाशितम् आदिमध्यावसानेषु वैराग्याख्यान संयुतम् हरिलीला कथाव्रातामृतानन्दित सत्सुरम् सर्ववेदान्तसारं यत् ब्रह्मात्मैकत्वलक्षणम् वस्तु अद्वितीयं तन्निष्ठं कैवल्येकः प्रयोजनम् प्रौष्टपद्या पौर्णमास्यां हेमसिंह समन्वितम् ददाति यो भागवतं स याति परमां गतिम् राजन्ते दावरण्यानि पुराणानि सतां गणे यावन्न दृश्यते साक्षात् श्रीमद्भागवतं परम् सर्ववेदान्तसारं हि श्रीभागवतमेष्यते तद् रसामृततृप्तस्य नान्यत्र स्यात् रतिः क्वचित् निम्नगानां यथा गङ्गा देवानाम् अच्युतो यथा वैष्णवानां यथा शम्भुः पुराणानाम् इदं तथा क्षेत्राणां चैव सर्वेषां यथा काशीः अनुत्तमा तथा पुराणव्रातानां श्रीमद्भागवतं द्विजाः श्रीमद्भागवतं पुराणममलं यद्वैष्णवानां प्रियम् यस्मिन् पारमहंस्यम् एकममलं ज्ञानं परं गीयते तत्र ज्ञान विराग भक्ति सहितं नैष्कर्म्यम् आविष्कृतम् तत् शृण्वन् विपठन् विचारणपरः भक्त्या विमुच्येन्नरः कस्मेन विभासितोऽयमतुलः ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा योगीन्द्राय तदात्मनाथ भगवते राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं
सत्यं परं धीमहि। नमस्तस्मै भगवते वासुदेवाय साक्षिणे यैदं कृपया कस्मै याचचक्षे मुमुक्षवे। योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसार तत्पदष्टम्यो विष्णुरातम् अमूमचत्। भवे भवे यथा भक्तिः पादयोस्तव जायते तथा कुरुष्व देवेश नातस्त्वं नो यतः प्रभो। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामः दुःखशमनः तं नमामि हरिं परम्। भवे भवे यथा भक्तिः पादयोस्तव जायते तथा कुरुष्व देवेश नाथः त्वं नो यतः प्रभो। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वादशस्कन्धे त्रयोदशोऽध्यायः। इति द्वादशस्कन्धः समाप्तः। तमद्भुतं बालकमम्बुजीक्षणं चतुर्भुजं शङ्खगदायुधायुधं श्रीवत्सलक्ष्मं गणशोभिकौस्तुभं पीताम्बरं सान्द्रपयोधसौभगं महार्हवैदूर्यकिरीटकुण्टलत्विषा परिष्वक्तसहस्रकुन्तलम् उद्धाम कञ्चङ्गदकङ्कणादिभिः विरोचमानं वसुदेव ऐक्षत्। राधिका रमण भक्त कोलाहल लाल की जय। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय। सर्वत्र गोविंद नाम संकीर्तनम गोविंदा गोविंदा।